अथ पुरुष सूक्तम सहस्र शीर्षेति षोडशर्चस्य सूक्तस्य नारायण ऋषिः अनुष्टुप् छन्दः अन्त्यातिष्टुप् परमपुरुषो देवता पुरुष सूक्त पठने विनियोगः। ॐ सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद सभूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् उताम्रो तत्त्वशेषानो यदन्नेनातिरोहति एतावानस्य महिमा अतो जायांश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वोदयित् पुरुषः पादोस्नेहा भावत्पुनः ततो विश्वं व्याक्रामत शासनानशने अभि तस्माद् विराल जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तोऽस्यासीदाज्यं ग्रीष्मयिद्मशरद्भिः तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमाग्रतः तेन देवा अयजन्त साध्यारुषयश्च ये तस्मादज्ञात् सर्वहुत संभृतम् ऋषदाज्यं पशूंताश्चक्रे वायव्या नारण्यान् ग्राम्याश्च ये तस्मादज्ञात् सर्वौत ऋचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्माद्यदुस्तस्मादजायत तस्मादश्वा अजायन्त एकेचो भयादतः गावोह जज्ञिरे तस्माज्जात अजावयाः यत्पुरुषं व्यदधुः कथिदा व्याकल्पयन् मुखं किमास्य कौ बाहू का ऊरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यासीदन्तरिक्षं शीष्णोद्यौ समावर्तत पद्भ्यां भूमिर्दिशश्रोत्रा तथा लोकां अकल्पयन् सप्तास्यासन् परिदयस्त्रीः सप्त समिधकृताः देवा यद्यज्ञं तन्वानाम् अभाद्नन् पुरुषं पशुं यज्ञेन यज्ञमायजन्त देवा स्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः।
ओम।